ओम नमो भगवते वासुदेवाय। श्रीमद्भागवतमहात्म्यम् अथ प्रथमोऽध्यायः। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातरया जुहाव। पुत्रेति तन्मयतया तरवो विनेदोस्तं सर्वभूतहृदयं मुनिमानतोऽस्मि। नैमिषेषु तमासीनमभिवाद्य महामतिं कथामृतरसास्वाद कुशलः शौनको ब्रवीत्। शौनक उवाच अज्ञानध्वान्तविध्वंस कोटिसूर्यसमप्रभा सूताख्या हि कथासारं मम कर्णरसायनं। भक्तिज्ञानविरागाप्तो विवेको वर्धते महान् मायामोहनिरासश्च वैष्णवे क्रियते कथम्। इह घोरे कलौ प्रायो जीवश्चासुरतां गतः क्लेशाक्रान्तस्य तस्यैव शोधने किं परायणं। श्रेयसां यद् भवेत् श्रेयः पावनानां च पावनं कृष्णप्राप्तिकरं शश्वत साधनं तदवदाधुना। चिन्तामणिर्लोकसुखं सुरद्रुः स्वर्गसम्पदं प्रयच्छति गुरुः प्रीतो वैकुण्ठं योगिदुर्लभं। सूत उवाच प्रीतिः शौनकचित्ते ते यतो वच्मि विचार्य च सर्वसिद्धान्तनिष्पन्नं संसारभयनाशनं भक्त्योगवर्धनं यच्च कृष्णसन्तोषहेतुकं तदहं ते विधास्यामि सावधानतया शृणु। कालव्यालमुखग्रास त्रासनिर्णाशहेतवे श्रीमद्भागवतं शास्त्रं कलौकीरेण भासितम्। एतस्मादपरं किञ्चिन् मनः शुद्ध्यै न विद्यते जन्मान्तरे भवेत् पुण्यं तदा भागवतं लभेत्। परीक्षिते कथां वक्तुं सभायां संस्थिते सुखे सुधाकुम्भं गृहीत्वैव देवास्तत्र समागमन्। सुखं नत्वा वदन् सर्वे स्वाकार्यकुशलासुराः कथासुधां प्रयक्षस्व गृहीत्वैव सुधामिमाम्। एवं विनिमये जाते सुधाराज्ञा प्रपीयतां प्रपास्यामो वयं सर्वे श्रीमद्भागवतामृतं। क्व सुधा क्व कथा लोके क्व काचः क्व मणिर्महान् ब्रह्मरातो विचार्यैवं तदा देवाञ्जः सः। अभक्तांस्तांश्च विज्ञाय न ददौ सा कथामृतं श्रीमद्भागवती वार्ता सुराणामपि दुर्लभा। राज्ञो मोक्षं तथा वीक्ष्य पुराधातापि विस्मितः सत्यलोके तुलां बद्ध्वा तोलयत साधनान्यजः। लघुन्यन्यानि जातानि गौरवेण इदं महत् तदा ऋषिगणाः सर्वे विस्मयं परमं ययुः। मेनिरे भगवद्रूपं शास्त्रं भागवतं कलौ पठनात् श्रवणात् सद्यो वैकुण्ठफलदायकम्। सप्ताहेन श्रुतं चैतत् सर्वथा मुक्तिदायकम् सनकाद्यैः पुरा प्रोक्तं नारदाय दयापरैः। यद्यपि ब्रह्मसम्बन्धात् श्रुतमेतत् सुरर्षिणा सप्ताह श्रवणविधि कुमारैस्तस्य भासितः। शौनक उवाच लोकविग्रहमुक्तस्य नारदस्यास्थिरस्य च विधिश्रवे कुतः प्रीतिः संयोगः कुत्र तैः सह। सूत उवाच अत्र ते कीर्तयिष्यामि भक्तियुक्तं कथानकं सुखेन मम यत्प्रोक्तं रहस्यं विचार्य च। एकदा हि विशालायां चत्वारा ऋषयो मलाः सत्सङ्गार्थं समायाता ददृशुस्तत्र नारदं। कुमारा ऊचुः कथं ब्रह्मन् दीनमुखः कुतश्चिन्तातुरो भवान् त्वरितं गम्यते कुत्र कुतश्चागमनं तव। इदानीं शून्यचित्तोऽसि गतवित्तो यथा जनः तवेदं मुक्तसङ्गस्य नोचितं वद कारणं। नारद उवाच अहं तु पृथिवीं यातो ज्ञात्वा सर्वोत्तमामिति पुष्करं च प्रयागं च काशीं गोदावरीं तथा हरिक्षेत्रं कुरुक्षेत्रं श्रीरङ्गं सेतुबन्धनम्। एवमादिषु तीर्थेषु भ्रममाण इतस्ततः नापश्यं कुत्रचिच्छर्म मनः सन्तोषकारकं कलिना धर्ममित्रेण धरेयं बाधिताधुना। सत्यं नास्ति तपः शौचं दयादानं न विद्यते उदरं भरिणो जीवा
वराकाः कूटभाषिणः मन्दाः सुमन्दमतयो मन्दभाग्याह्युपद्रुताः पाखण्डनिरताः सन्तो विरक्ताः सा परिग्रहा तरुणी प्रभुता गेहे श्यालको बुद्धिदायकः कन्या विक्रयणो लोभात् दम्पतीनां च कल्कनम् आश्रमा यवनैरुद्धास्तीर्थानि सरितस्तथा देवतायतनान्यत्र दुष्टैर्नष्टानि भूरिशः न योगी नैव सिद्धो वा न ज्ञानी सत्क्रियो नरः कलिदा वा नलेनाद्य साधनं भस्मतां गतम् अट्टशूला जनपदाः शिवशूला दुजातयः कामिन्यः केशशूलिन्यः सम्भवन्ति कलाविह एवं पश्यन् कलेरदोषान् पर्यटन् नवनीमहं यामुनं तटमापन्नो यत्र लीला हरेरभूत् तत्राश्चर्यं मया दृष्टं श्रूयतां तन्मुनीश्वराः एका तु तरुणी तत्र निशरणा खिन्नमानसा वृद्धौ द्वौ पतितौ पार्श्वे निःश्वसन्तावचेतनौ शुश्रूषन्ति प्रबोधन्ते रुदती च तयोः पुरः दश दिक्षु निरीक्षन्ति रक्षितारं निजं वपुः बीज्यमाना शतस्त्रीभिर्बोध्यमाना मुहुर्मुहुः दृष्ट्वा दूरात् गतः सोऽहं कौतुकेन तदन्तिकं मां दृष्ट्वा चोथिता बाला बिह्वला चाब्रवीदवचः बालोवाच भो भोः साधो क्षणं तिष्ठ मच्चिन्तामपि नाशय दर्शनं तव लोकस्य सर्वथा गहरं परं बहुधा तव वाक्येन दुःखशान्तिर्भविष्यति यदा भाग्यं भवेद् भूरि भवतो दर्शनं तदा नारद उवाच काशी त्वं काविमौचे मा नार्यः काः पद्मलोचनाः वद देवी सविस्तारं स्वस्य दुःखस्य कारणं बालोवाच अहं भक्तिरिति ख्याता इमौ मे तनयौ मतौ ज्ञानवैराग्यनामानौ कालयोगेन जर्जरौ गङ्गाद्याः सरितश्चेमा मत्सेवार्थं समागताः तथापि न च मे श्रेयः सेवितायाः सुरैरपि इदानीं शृणु मद्वार्तां सचितस्त्वं तपोधना वार्ता मे वितताप्यस्ति तां श्रुत्वा सुखमावह उत्पन्ना द्रविणे साहं वृद्धिं कर्णाटके गता क्वचिन महाराष्ट्रे गुर्जरे जीर्णतां गता तत्र घोरकलेर्योगात् पाखण्डैखण्डिताङ्गकाः दुर्बलां चिरं याताः पुत्राभ्यां सह मन्दतां वृन्दावनं पुनः प्राप्य नवीनेव स्वरूपिणी जाताहं युवती सम्यक् प्रेष्ठरूपा तु साम्प्रतम् इमौ तु सैतावत्र सुतौ मे क्लिश्यतः श्रमाद् इदं स्थानं परित्यज्य विदेशं गम्यते मया जरढत्वं समायातौ तेन दुःखेन दुःखिता साहं तु तरुणीकसमात् सुतौ वृद्धाभिमौ कुतः त्रयाणां सहचारित्वाद् वैपरीत्यं कुतः स्थितं घटते जरठा मातास्तरुणौ तनयाविति अतः शोचामि चात्मानं विस्मयाभिष्टमानसा वद योगनिधे धीमं कारणं चात्र किं भवेत् नारद उवाच ज्ञानेनात्मनि पश्यामि सर्वमेतत्तवानघे नाविषादस्त्वया कार्यो हरिः संते करिष्यति सूत उवाच क्षणमात्रेण तज ज्ञात्वा वाक्यमुचे मुनीश्वरः नारद उवाच शृणुष्वावहितावाले युगोऽयं दारुणः कली तेन लुप्ता सदाचारो योगमार्गस्तपांसि च जना अघासुरा यन्ते साठ्य दुष्कर्मकारिणः यः सन्तो विषीदन्ति प्रहस्रन्ति ह्य साधवः दत्ते धैर्यं तु यो धीमान् साधीरः पण्डितोऽथवा अस्पृश्या नवलोकेयं शेषभारकरी धरा वर्षे वर्षे क्रमाज्जाता मङ्गलं नापि दृश्यते ना त्वमपि सुतैः साकं ना त्वामपि सुतैः साकं कोऽपि पश्याति साम्प्रतम् उपेक्षितानुरागान्धैर्जर्जत्वेन संस्थिता वृन्दावनस्य संयोगात् पुनस्त्वं तरुणी न वा धन्यं वृन्दावनं तेन भक्तिर्नृत्यति यत्र च अत्रेमौ ग्राहका भावान् न जरामपि मुञ्जतः किञ्चिदात्मसुखेनेह प्रसुप्तिर्मन्यते नयोः भक्तिरुवाच कथं परीक्षिता राज्ञा स्थापितो ह्यः
शुचिः कलिः प्रवृत्ते तु कलौ सर्वसारः कुत्र गतो महान् करुणापरेण हरिणाप्य धर्मः कथमीक्षते इमं मे संशयं छिन्देत् तद्वाचा सुखितास्म्यहम्। नारद उवाच यदि पृष्टस्त्वया बाले प्रेमता श्रवणं कुरु सर्वं वक्ष्यामि ते भद्रे कस्मलं ते गमिष्यति। यदा मुकुन्दो भगवान् क्ष्मां त्यक्त्वा स्वपदं गतः तद्दिनात् कलिरायातः सर्वसाधनबाधकः दृष्टो दिग्विजये राज्ञा दीनवक्षरणं गतः नामया मारणीयोऽयं सारंग इव सारभोग यत्फलं नास्ति तपसा न योगेन समाधिना तत्फलं लभते सम्यक् कलौ केशवकीर्तनात्। एकाकारं कलिं दृष्ट्वा सारवत्सारिणीरसं विष्णुरातः स्थापितवान् कलिजानां सुखाय च कुकर्माचरणात् सारः सर्वतो निर्गतो धुना पदार्थाः संस्थिता भूमौ बीजहीनास्तु सा यथा विप्रैर्भागवती वार्ता गेहे गेहे जने जने कारिता कणलोभेन कथास्ता सारस्ततो गतः। अत्युग्रभूरिकर्माणो नास्तिकारौरवा जनाः तेऽपि तिष्ठन्ति तीर्थेषु तीर्थसारस्ततो गतः कामक्रोधमहालोभ तृष्णाव्याकुलचेतसः तेऽपि तिष्ठन्ति तपसि तपः सारस्ततो गतः मनसश्चाजया लोभात् दम्भात् पाखण्डसंश्रयात् शास्त्रानभ्यसनाच्चैव ध्यानयोगफलं गतम्। पंडितास्तु कलत्रेण रमन्ते महिषा इव पुत्रस्योत्पादने दक्षा अधक्षा मुक्तिसाधने नहि वैष्णवता कुत्र संप्रदाय पुरःसरा एवं प्रलयतां प्राप्तो वस्तुसारः स्थले स्थले अयं तु युगधर्मो हि वर्तते कस्य दूषणम् अतस्तु पुण्डरीकाक्षः सहते निकटे स्थितः सूत उवाच इति तद्वचनं श्रुत्वा विस्मयं परमं गता भक्तिरुचे वचो भूया श्रूयतां तच्च शौनका भक्तिरुवाच सुरर्षे त्वं हि धन्योऽसि मद्भाग्येन समागतः साधूनां दर्शनं लोके सर्वसिद्धिकरं परं जयति जगति मायां यस्य कायाधवस्ते वचन रचनमेकं केवलं चाकलय्या ध्रुवपदमपि यातो यति कृपातो ध्रुवोऽयं सकलकुशलपात्रं ब्रह्मपुत्रं नतास्मि। ओम जय जय श्री पद्म पुराणे उत्तरखंडे श्रीमद्भागवत महात्म्ये भक्ति नारद समागमो नाम प्रथमोस्तवः। श्री कृष्ण चरण कमलार्पणमस्तु। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः। आप सभी को राधे राधे। आशा करते हैं कि यह भागवत मूल पाठ महात्मा का प्रथम अध्याय आपके लिए उपयोगी साबित होगा। अगर अच्छा लगा हो तो उसको लाइक करें, शेयर करें, चैनल को सब्सक्राइब कर इसके सदस्य बन जाएं कि आने वाले जो भी वीडियो आपको जो है तो इसमें उपलब्ध कराए जाएं तो आपको मिल जाएं, प्राप्त हो जाएं। चलिए मिलते हैं अगले वीडियो पर। तब तक के लिए जय श्री राधे, जय श्री कृष्ण। आनंद से रहिए, अध्ययन करते रहिए।